श्री त्रिपुर भैरवी रक्षा स्तोत्रम्। भैरवीं शरणं यामि त्रिपुरे त्वं जगत्प्रिये घोररूपे महाशक्ते सर्वसिद्धिप्रदायिनी कालरात्रिस्वरूपा त्वं रक्तनेत्रा महातपः दुष्टनाशिनि दुर्गे त्वं भक्तरक्षाविहारिणी त्रिनेत्रधारिणी शक्ते चक्रगदाधराम्बिके त्रिविधा प्रेतबाधा हि नश्यते त्वत्कथास्मृतौ भूतपिशाचसङ्घातं नाशयन्ति नाम ते त्राहि त्राहि महाभीते पालयस्व महामते। भैरवी त्वं महेशानी कालिके चण्डिके नमः। दुष्करं यत्कृतं पापं तद्दग्धं तव कीर्तने रक्तबीजविनाशिनी महामाया सुरेश्वरी सर्वरोगहरां देवी कृपां कुरु नमोऽस्तु ते। शिवसंयुक्ते शक्तिषु श्रेष्ठे त्रिपुरे महाद्युते सर्वदुःखनिवारिणी वरदे शरणं मम। राजद्वारे विपत्तौ वा युद्धे मृत्युभयेषु च त्रिपुरे त्वां स्मरन् भक्तः मोक्षं लभते ध्रुवं। शत्रुहन्ते सङ्कटघ्नी कामदासुरसुन्दरी सिद्धिदात्री महामाया नमस्ते मातरं सदा। जपमालां कृपाणिं च खड्गं त्रिशूलमुत्तमं धारयन्ते भयघ्नी त्वं नमस्ते भक्तवत्सले। इदं स्तोत्रं त्रिपुरायाः श्रद्धया यः पठेन्नरः सर्वरक्षाप्रसादेन लभते नात्र संशयः। भैरवीं शरणं यामि त्रिपुरे त्वं जगत्प्रिये घोररूपे महाशक्ते सर्वसिद्धिप्रदायिनी कालरात्रिस्वरूपा त्वं रक्तनेत्रा महातपः दुष्टनाशिनि दुर्गे त्वं भक्तरक्षाविहारिणी त्रिनेत्रधारिणी शक्ते चक्रगदाधराम्बिके त्रिविधा प्रेतबाधा हि नश्यते त्वत्कथास्मृतौ भूतपिशाचसङ्घातं नाशयन्ति नाम ते त्राहि त्राहि महाभीते पालयस्व महामते। भैरवी त्वं महेशानी कालिके चण्डिके नमः। दुष्करं यत्कृतं पापं तद्दग्धं तव कीर्तने रक्तबीजविनाशिनी महामाया सुरेश्वरी सर्वरोगहरां देवी कृपां कुरु नमोऽस्तु ते। शिवसंयुक्ते शक्तिषु श्रेष्ठे त्रिपुरे महाद्युते सर्वदुःखनिवारिणी वरदे शरणं मम। राजद्वारे विपत्तौ वा युद्धे मृत्युभयेषु च त्रिपुरे त्वां स्मरन् भक्तः मोक्षं लभते ध्रुवं। शत्रुहन्ते सङ्कटघ्नी कामदासुरसुन्दरी सिद्धिदात्री महामाया नमस्ते मातरं सदा। जपमालां कृपाणिं च खड्गं त्रिशूलमुत्तमं धारयन्ते भयघ्नी त्वं नमस्ते भक्तवत्सले। इदं स्तोत्रं त्रिपुरायाः श्रद्धया यः पठेन्नरः सर्वरक्षाप्रसादेन लभते नात्र संशयः। भैरवीं शरणं यामि त्रिपुरे त्वं जगत्प्रिये घोररूपे महाशक्ते सर्वसिद्धिप्रदायिनी कालरात्रिस्वरूपा त्वं रक्तनेत्रा महातपः दुष्टनाशिनि दुर्गे त्वं। भक्तरक्षाविहारिणी त्रिनेत्रधारिणी शक्ते चक्रगदाधराम्बिके त्रिविधा प्रेतबाधा हि नश्यते त्वत्कथास्मृतौ भूतपिशाचसङ्घातं नाशयन्ति नाम ते त्राहि त्राहि महाभीते पालयस्व महामते। भैरवी त्वं महेशानी कालिके चण्डिके नमः। दुष्करं यत्कृतं पापं तद्दग्धं तव कीर्तने रक्तबीजविनाशिनी महामाया सुरेश्वरी सर्वरोगहरां देवी कृपां कुरु नमोऽस्तु ते। शिवसंयुक्ते शक्तिषु श्रेष्ठे त्रिपुरे महाद्युते सर्वदुःखनिवारिणी वरदे शरणं मम। राजद्वारे विपत्तौ वा युद्धे मृत्युभयेषु च त्रिपुरे त्वां स्मरन् भक्तः मोक्षं लभते ध्रुवं। शत्रुहन्ते सङ्कटघ्नि कामदासुरसुन्दरी सिद्धिदात्री महामाया नमस्ते मातरं सदा। जपमालां कृपाणिं च खड्गं त्रिशूलमुत्तमं धारयन्ते भयघ्नि त्वं नमस्ते भक्तवत्सले। इदं स्तोत्रं त्रिपुरायाः श्रद्धया यः पठेन्नरः सर्वरक्षाप्रसादेन लभते नात्र संशयः। भैरवीं शरणं यामि त्रिपुरे त्वं जगत्प्रिये घोररूपे महाशक्ते सर्वसिद्धिप्रदायिनी कालरात्रिस्वरूपा त्वं रक्तनेत्रा महातपः दुष्टनाशिनि दुर्गे त्वं भक्तरक्षाविहारिणी त्रिनेत्रधारिणी शक्ते चक्रगदाधराम्बिके त्रिविधा प्रेतबाधा हि नश्यते त्वत्कथास्मृतौ भूतपिशाचसङ्घातं नाशयन्ति नाम ते त्राहि त्राहि महाभीते पालयस्व महामते। भैरवी त्वं महेशानी कालिके चण्डिके नमः। दुष्करं यत्कृतं पापं तद्दग्धं तव कीर्तने रक्तबीजविनाशिनी महामाया सुरेश्वरी सर्वरोगहरां देवी कृपां कुरु नमोऽस्तु ते। शिवसंयुक्ते शक्तिषु श्रेष्ठे त्रिपुरे महाद्युते सर्वदुःखनिवारिणी वरदे शरणं मम। राजद्वारे विपत्तौ वा युद्धे मृत्युभयेषु च त्रिपुरे त्वां स्मरन् भक्तः मोक्षं लभते ध्रुवं। शत्रुहन्ते सङ्कटघ्नि कामदासुरसुन्दरी सिद्धिदात्री महामाया नमस्ते मातरं सदा। जपमालां कृपाणिं च खड्गं त्रिशूलमुत्तमं धारयन्ते भयघ्नि त्वं नमस्ते भक्तवत्सले। इदं स्तोत्रं त्रिपुरायाः श्रद्धया यः पठेन्नरः सर्वरक्षाप्रसादेन लभते नात्र संशयः। भैरवीं शरणं यामि त्रिपुरे त्वं जगत्प्रिये घोररूपे महाशक्ते सर्वसिद्धिप्रदायिनी कालरात्रिस्वरूपा त्वं रक्तनेत्रा महातपः दुष्टनाशिनि दुर्गे त्वं भक्तरक्षाविहारिणी त्रिनेत्रधारिणी शक्ते चक्रगदाधराम्बिके त्रिविधा प्रेतबाधा हि नश्यते त्वत्कथास्मृतौ भूतपिशाचसङ्घातं नाशयन्ति नाम ते त्राहि त्राहि महाभीते पालयस्व महामते। भैरवी त्वं महेशानी कालिके चण्डिके नमः। दुष्करं यत्कृतं पापं तद्दग्धं तव कीर्तने। रक्तबीजविनाशिनी महामाया सुरेश्वरी सर्वरोगहरां देवी कृपां कुरु नमोऽस्तु ते। शिवसंयुक्ते शक्तिषु श्रेष्ठे त्रिपुरे महाद्युते सर्वदुःखनिवारिणी वरदे शरणं मम। राजद्वारे विपत्तौ वा युद्धे मृत्युभयेषु च त्रिपुरे त्वां स्मरन् भक्तः मोक्षं लभते ध्रुवं। शत्रुहन्ते सङ्कटघ्नि कामदासुरसुन्दरी सिद्धिदात्री महामाया नमस्ते मातरं सदा। जपमालां कृपाणिं च खड्गं त्रिशूलमुत्तमं धारयन्ते भयघ्नि त्वं नमस्ते भक्तवत्सले। इदं स्तोत्रं त्रिपुरायाः श्रद्धया यः पठेन्नरः सर्वरक्षाप्रसादेन लभते नात्र संशयः। भैरवीं शरणं यामि त्रिपुरे त्वं जगत्प्रिये घोररूपे महाशक्ते सर्वसिद्धिप्रदायिनी। कालरात्रिस्वरूपा त्वं रक्तनेत्रा महातपः दुष्टनाशिनि दुर्गे त्वं भक्तरक्षाविहारिणी। त्रिनेत्रधारिणी शक्ते चक्रगदाधराम्बिके त्रिविधा प्रेतबाधा हि नश्यते त्वत्कथा स्मृतौ। भूतपिशाचसङ्घातं नाशयन्ति नाम ते त्राहि त्राहि महाभीते पालयस्व महामते। भैरवी त्वं महेशानी कालिके चण्डिके नमः। दुष्करं यत्कृतं पापं तद्दग्धं तव कीर्तने। रक्तबीजविनाशिनी महामाया सुरेश्वरी सर्वरोगहरां देवी कृपां कुरु नमोऽस्तु ते। शिवसंयुक्ते शक्तिषु श्रेष्ठे त्रिपुरे महाद्युते सर्वदुःखनिवारिणी वरदे शरणं मम। राजद्वारे विपत्तौ वा युद्धे मृत्युभयेषु च त्रिपुरे त्वां स्मरन् भक्तः मोक्षं लभते ध्रुवं। शत्रुहन्ते सङ्कटघ्नि कामदासुरसुन्दरी सिद्धिदात्री महामाया नमस्ते मातरं सदा। जपमालां कृपाणिं च खड्गं त्रिशूलमुत्तमं धारयन्ते भयघ्नि त्वं नमस्ते भक्तवत्सले। इदं स्तोत्रं त्रिपुरायाः श्रद्धया यः पठेन्नरः सर्वरक्षाप्रसादेन लभते नात्र संशयः। भैरवीं शरणं यामि त्रिपुरे त्वं जगत्प्रिये घोररूपे महाशक्ते सर्वसिद्धिप्रदायिनी। कालरात्रिस्वरूपा त्वं रक्तनेत्रा महातपः दुष्टनाशिनि दुर्गे त्वं भक्तरक्षाविहारिणी। त्रिनेत्रधारिणी शक्ते चक्रगदाधराम्बिके त्रिविधा प्रेतबाधा हि नश्यते त्वत्कथा स्मृतौ। भूतपिशाचसङ्घातं नाशयन्ति नाम ते त्राहि त्राहि महाभीते पालयस्व महामते। भैरवी त्वं महेशानी कालिके चण्डिके नमः। दुष्करं यत्कृतं पापं तद्दग्धं तव कीर्तने। रक्तबीजविनाशिनी महामाया सुरेश्वरी सर्वरोगहरां देवी। कृपां कुरु नमोऽस्तु ते। शिवसंयुक्ते शक्तिषु श्रेष्ठे त्रिपुरे महाद्युते सर्वदुःखनिवारिणी वरदे शरणं मम। राजद्वारे विपत्तौ वा युद्धे मृत्युभयेषु च त्रिपुरे त्वां स्मरन् भक्तः मोक्षं लभते ध्रुवं। शत्रुहन्ते सङ्कटघ्नि कामदासुरसुन्दरी सिद्धिदात्री महामाया नमस्ते मातरं सदा। जपमालां कृपाणिं च खड्गं त्रिशूलमुत्तमं धारयन्ते भयघ्नि त्वं नमस्ते भक्तवत्सले। इदं स्तोत्रं त्रिपुरायाः श्रद्धया यः पठेन्नरः सर्वरक्षाप्रसादेन लभते नात्र संशयः। भैरवीं शरणं यामि त्रिपुरे त्वं जगत्प्रिये घोररूपे महाशक्ते सर्वसिद्धिप्रदायिनी। कालरात्रिस्वरूपा त्वं रक्तनेत्रा महातपः दुष्टनाशिनि दुर्गे त्वं भक्तरक्षाविहारिणी। त्रिनेत्रधारिणी शक्ते चक्रगदाधराम्बिके त्रिविधा प्रेतबाधा हि नश्यते त्वत्कथा स्मृतौ। भूतपिशाचसङ्घातं नाशयन्ति नाम ते त्राहि त्राहि महाभीते पालयस्व महामते। भैरवी त्वं महेशानी कालिके चण्डिके नमः। दुष्करं यत्कृतं पापं तद्दग्धं तव कीर्तने। रक्तबीजविनाशिनी महामाया सुरेश्वरी सर्वरोगहरां देवी कृपां कुरु नमोऽस्तु ते। शिवसंयुक्ते शक्तिषु श्रेष्ठे त्रिपुरे महाद्युते सर्वदुःखनिवारिणी वरदे शरणं मम। राजद्वारे विपत्तौ वा युद्धे मृत्युभयेषु च त्रिपुरे त्वां स्मरन् भक्तः मोक्षं लभते ध्रुवं। शत्रुहन्ते सङ्कटघ्नि कामदासुरसुन्दरी सिद्धिदात्री महामाया नमस्ते मातरं सदा। जपमालां कृपाणिं च खड्गं त्रिशूलमुत्तमं धारयन्ते भयघ्नि त्वं नमस्ते भक्तवत्सले। इदं स्तोत्रं त्रिपुरायाः श्रद्धया यः पठेन्नरः सर्वरक्षाप्रसादेन लभते नात्र संशयः। भैरवीं शरणं यामि त्रिपुरे त्वं जगत्प्रिये घोररूपे महाशक्ते सर्वसिद्धिप्रदायिनी। कालरात्रिस्वरूपा त्वं रक्तनेत्रा महातपः दुष्टनाशिनि दुर्गे त्वं भक्तरक्षाविहारिणी। त्रिनेत्रधारिणी शक्ते चक्रगदाधराम्बिके त्रिविधा प्रेतबाधा हि नश्यते त्वत्कथा स्मृतौ। भूतपिशाचसङ्घातं नाशयन्ति नाम ते त्राहि त्राहि महाभीते पालयस्व महामते। भैरवी त्वं महेशानी कालिके चण्डिके नमः। दुष्करं यत्कृतं पापं तद्दग्धं तव कीर्तने। रक्तबीजविनाशिनी महामाया सुरेश्वरी सर्वरोगहरां देवी कृपां कुरु नमोऽस्तु ते। शिवसंयुक्ते शक्तिषु श्रेष्ठे त्रिपुरे महाद्युते सर्वदुःखनिवारिणी वरदे शरणं मम। राजद्वारे विपत्तौ वा युद्धे मृत्युभयेषु च त्रिपुरे त्वां स्मरन् भक्तः मोक्षं लभते ध्रुवं। शत्रुहन्ते सङ्कटघ्नी कामदासुरसुन्दरी सिद्धिदात्री महामाया नमस्ते मातरं सदा। जपमालां कृपाणिं च खड्गं त्रिशूलमुत्तमं धारयन्ते भयघ्नी त्वं नमस्ते भक्तवत्सले। इदं स्तोत्रं त्रिपुरायाः श्रद्धया यः पठेन्नरः सर्वरक्षाप्रसादेन लभते नात्र संशयः। भैरवीं शरणं यामि त्रिपुरे त्वं जगत्प्रिये घोररूपे महाशक्ते सर्वसिद्धिप्रदायिनी। कालरात्रिस्वरूपा त्वं रक्तनेत्रा महातपः दुष्टनाशिनि दुर्गे त्वं भक्तरक्षाविहारिणी। त्रिनेत्रधारिणी शक्ते चक्रगदाधराम्बिके त्रिविधा प्रेतबाधा हि नश्यते त्वत्कथास्मृतौ। भूतपिशाचसङ्घातं नाशयन्ति नाम ते त्राहि त्राहि महाभीते पालयस्व महामते। भैरवी त्वं महेशानी कालिके चण्डिके नमः। दुष्करं यत्कृतं पापं तद्दग्धं तव कीर्तने। रक्तबीजविनाशिनी महामाया सुरेश्वरी सर्वरोगहरां देवी कृपां कुरु नमोऽस्तु ते। शिवसंयुक्ते शक्तिषु श्रेष्ठे त्रिपुरे महाद्युते सर्वदुःखनिवारिणी वरदे शरणं मम। राजद्वारे विपत्तौ वा युद्धे मृत्युभयेषु च त्रिपुरे त्वां स्मरन् भक्तः मोक्षं लभते ध्रुवं। शत्रुहन्ते सङ्कटघ्नी कामदासुरसुन्दरी सिद्धिदात्री महामाया नमस्ते मातरं सदा। जपमालां कृपाणिं च खड्गं त्रिशूलमुत्तमं धारयन्ते भयघ्नी त्वं नमस्ते भक्तवत्सले। इदं स्तोत्रं त्रिपुरायाः श्रद्धया यः पठेन्नरः सर्वरक्षाप्रसादेन लभते नात्र संशयः। भैरवीं शरणं यामि त्रिपुरे त्वं जगत्प्रिये घोररूपे महाशक्ते सर्वसिद्धिप्रदायिनी। कालरात्रिस्वरूपा त्वं रक्तनेत्रा महातपः दुष्टनाशिनि दुर्गे त्वं भक्तरक्षाविहारिणी। त्रिनेत्रधारिणी शक्ते चक्रगदाधराम्बिके त्रिविधा प्रेतबाधा हि नश्यते त्वत्कथास्मृतौ। भूतपिशाचसङ्घातं नाशयन्ति नाम ते त्राहि त्राहि महाभीते पालयस्व महामते। भैरवी त्वं महेशानी कालिके चण्डिके नमः। दुष्करं यत्कृतं पापं तद्दग्धं तव कीर्तने। रक्तबीजविनाशिनी महामाया सुरेश्वरी सर्वरोगहरां देवी कृपां कुरु नमोऽस्तु ते। शिवसंयुक्ते शक्तिषु श्रेष्ठे त्रिपुरे महाद्युते सर्वदुःखनिवारिणी वरदे शरणं मम। राजद्वारे विपत्तौ वा युद्धे मृत्युभयेषु च त्रिपुरे त्वां स्मरन् भक्तः मोक्षं लभते ध्रुवं। शत्रुहन्ते सङ्कटघ्नी कामदासुरसुन्दरी सिद्धिदात्री महामाया नमस्ते मातरं सदा। जपमालां कृपाणिं च खड्गं त्रिशूलमुत्तमं धारयन्ते भयघ्नी त्वं नमस्ते भक्तवत्सले। इदं स्तोत्रं त्रिपुरायाः श्रद्धया यः पठेन्नरः सर्वरक्षाप्रसादेन लभते नात्र संशयः। श्रीत्रिपुरभैरवी रक्षा स्तोत्रं श्रीत्रिपुरभैरवी देव्यार्पणमस्तु।